पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्ति समन्वितम्। आरम्भं कुर्मः वयं सन्धिवर्गस्य स्वरसन्धिविषये अस्माकं विचारः चलति। तत्र वयं द्वित्रिविषयान् वयं चर्चितवन्तः। तत्र यण् सन्धि इति विषयः अस्माकं समाप्तः। तदुत्तरं यान्त वान्त आदेशसन्धि इत्यपि दृष्टम् अस्माभिः। पुनः गुणसन्धिः, वृद्धिसन्धिः, तदनन्तरं पूर्वरूप एकादेशः, पूर्वरूपसन्धिः। एतावत्पर्यन्तम् अस्माकं चर्चा जाता। तत्र पूर्वरूपसन्धिविषये अस्माकम् अन्तिमः वर्गः तत्र समाप्तः। तस्मिन् विषये किञ्चित् उक्त्वा गच्छामः। तत्र एतावत्पर्यन्तम् अस्माकं वर्गः जातः आसीत्। एतानि उदाहरणानि अपि अस्माभिः दृष्टानि। तदनन्तरम् अत्र केचन विशेषनियमाः सन्ति। ततः इदानीं वयम् अद्यतनवर्गस्य आरम्भं कुर्मः। तत्र केचन अपवादविषयः अस्ति। तत्र अहम् उक्तवान् यान्तवान्तसन्धेः अपवादः अस्ति पूर्वरूपसन्धिः इति एकः विषयः किञ्चित् मनसि स्थापनीयः। कारणं तत्र एङपदान्तादति इति अस्ति खलु, ए ओ इत्यस्मात् अकारे परे इति भवति। तर्हि कुत्रचित् यान्तवान्त आदेशसन्धेः एषः अपवादः अस्ति। अनन्तरम् अत्र कश्चन केवलं एतत् सर्वं स्मर्तव्यम् अस्माभिः। यदा अग्रे काले वयं शास्त्रं पठामः, व्याकरणं, तदा एतस्य इतोपि सम्यक् अवबोधः भवेत्। इदानीं केवलम् उपरि उपरि अहं विषयान् उपस्थापयामि। तत्र एवमस्ति, एतत् पश्यतु। समासे यत्र समासविषयः भवति, समासविषयः अस्माभिः अग्रे पठनीयः। समासे गोशब्दात् ह्रस्व आकारे परे, गोशब्दः, गो इति शब्दः, तस्मात् ह्रस्व अकारे परे प्रकृतिभावः पूर्वरूपम् अव इत्यादेशः च भवति इति एकः नियमः। तत्र कथमस्ति, गोशब्दात् ह्रस्वः अकारः परे भवति चेत् रूपत्रयं भवति, त्रिप्रकारकं रूपं भवति। तत्र एकं तु प्रकृतिभावः भवति, अपरं तु पूर्वरूपं भवति, अन्यथा अव इत्यादेशः च भवति। यदि गोशब्दात् अकारं विहाय अन्येषु स्वरेषु परेषु ओकारस्य अव अथवा आव इति भवति। गोशब्दात् अव इति भवति, अन्यथा आव इति भवति। तत्र उभयत् अव इति च आदेशः भवति। अव परेषु गोशब्दस्य ओकारस्य अव इति आव इति च आदेशो भवतः। यथा तत्र एवमस्ति, उदाहरणं दर्शयामि। पश्यतु, अत्र गो इति शब्दः, तस्मात् अग्रम् इति शब्दः। तर्हि पश्यतु, त्रिधा रूपाणि भवन्ति, त्रिप्रकारकं भवति। तत्र
तत्र पश्यतु गो अग्रम इति प्रकृतिभावः, गोग्रम इति पूर्वरूपं, गवाग्रम इति तत्र गवाग्रम इति अवादेशः भवति। एवं त्रिप्रकारकरूपाणि भवन्ति। पश्यतु गो शब्दात् अजिनम् इति शब्दः। तर्हि गो अजिनं प्रकृतिभावः, गोजिनं गवाजिनम् इति रूपत्रयं भवति। गो शब्दात् यदा वयं पश्यामः उष्ट्रम् इति अकारं विहाय अन्य शब्दः भवति चेत् किं भवति? गवोष्ट्रम् इति एकं रूपं भवति, गवुष्ट्रम् इति एकं रूपं भवति। तत्र ओकारस्य अव आदेशः भवति, ओकारस्य अवादेशः भवति। एते विशेषनियमः। गो एतत् सर्वं विशेषसूत्राणि सन्ति। सर्वत्र विभाषा गोः इति पाणिनेः एकं सूत्रमस्ति। सर्वत्र विभाषा गोः इति क्षम्यताम्, सर्वत्र विभाषा गोः इति एकः नियमः अस्ति, एकं सूत्रमस्ति। तत् सर्वत्र विभाषा गोः इति तद् आधारेण एवं भिन्न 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 नियमाः भवन्ति। तत्र सूत्रद्वयमस्ति, सर्वत्र विभाषा गोः अनन्तरम् अवङ्गस्फोटायनस्य इति सूत्रद्वयम् अस्ति तत्र। तद् आधारेण एते नियमाः भवन्ति। अहम् इदानीं सूत्रविवरणं न करिष्यामि, केवलं भवतः ज्ञानाय केवलं सूत्राणि दर्शयामि अहम्। एकं सूत्रमस्ति, एतदस्ति सर्वत्र विभाषा गोः इति एकं सूत्रम्। अपरं सूत्रमस्ति, दर्शयामि, पश्यामः वयं। सर्वत्र विभाषा गोः इति एतत् सूत्रमस्ति। कदाचित् एतत् उद्घाटितुं किञ्चित् समयः भवति। मम अत्र इंटरनेट स्पीड किञ्चित् न्यूनमस्ति अद्य। अस्तु नाम, यदा उद्घाटितं भवति तदा वयं पश्यामः। सर्वत्र विभाषा गोः इति एकं सूत्रं। तद् अपरं सूत्रम् अस्ति अवङ्गस्फोटायनस्य इति एकं सूत्रमस्ति। अवङ्गस्फोटायनस्य, यदा भवतः हस्ते सन्धि इति पुस्तकमस्ति चेत् तस्य टिप्पणी मध्ये अयं विषयः दत्तः अस्ति। तद् टिप्पणी मध्ये तत्र दत्तः अस्ति, भवन्तः तद् द्रष्टुं शक्नुवन्ति। पश्यतु, अत्र सर्वत्र विभाषा गोः इति एकं सूत्रम्। अर्थात् गो शब्दस्य अन्ते विद्यमानात् एकारात् ओकारात्, गो शब्दस्य अन्ते विद्यमानात् एकारात् स्व अकारे परे लोके वेदे च विकल्पेन प्रकृतिभावः भवति इति एकः नियमः। अपरः नियमः अपि अस्ति, अवङ्गस्फोटायनस्य इति एकः नियमः अस्ति। अवङ्गस्फोटायनस्य इति अस्ति, पश्यामः तत् सूत्रमपि अहं पश्यामि। अत्र अवङ्गस्फोटायनस्य इति तत्र सूत्रम्। अस्तु नाम, अवङ्गस्फोटायनस्य इत्यपि एकं सूत्रमस्ति। तद् सूत्रमपि तत्र यदा स्फोटायनः इति कश्चन आचार्यः, यथा पाणिनिः अस्ति तद्वद् कश्चन अपरः वैयाकरणः आसीत् स्फोटायनः इति। अर्थात् पाणिनेः पूर्वकालीनः आचार्यः अस्ति। स्फोटायनः पाणिनेः पूर्वकालिकः। कुत्रचित् पाणिनिना पूर्वकालिकानाम् आचार्याणां नियमः अपि स्वीकृतः। अनन्तरं तेषाम् उपरि आदरार्थं कुत्रचित् तेषां नामानि अपि अष्टाध्यायी ग्रन्थे सूचितानि सन्ति। यदा तत्र एकम् उदाहरणमस्ति अवङ्गस्फोटायनस्य इति। यदा ओतो गार्गस्य इत्यादि इत्यादि बहूनाम् आचार्याणां दश आचार्याणां स्मरणं
इदानीं वयम् अस्माकम् अग्रिमविषयं प्रति गच्छामः इति अहं कथितवान्। एतावदेव किञ्चित् विशेषनियमः, किञ्चित् शास्त्रज्ञानपूर्वकनियमः केवलम् उपस्थापितवान्, तावदेव अस्ति। अन्यत् अस्माकम् इदानीं सः विषयः अत्र समाप्तः। पररूपसन्धिः इति अग्रिमः विषयः। इतोपि अस्माभिः विषयद्वयम् अत्र अस्मिन् प्रकरणे चर्चनीयमस्ति। पररूपसन्धिः इति एकः विषयः, प्रकृतिभावः इति अपरः विषयः। इति अत्र विषयद्वयम् अस्माभिः अस्मिन् प्रकरणे अग्रे चर्चनीयमस्ति। तत्र एवमस्ति, इदानीं वयं पश्यामः पररूपसन्धि इति विषयं वयं पश्यामः। पररूपसन्धौ तत्र उदाहरणं तत्र कथं भवति तस्य नियमान् पश्यामः वयं। प्रथमं तत्र एवमस्ति, तत्र पश्यतु अ इति भवति, तदनन्तरं पुनः यदि एकारः भवति तथा ओकारः भवति चेत् तत्र ए इति भवति द्वयोः स्थाने, अथवा ओ इति भवति। तत्र किमस्ति इत्युक्ते तत्र विशेषनियमः अस्ति। तद् सर्वत्र न भवति, तत्र कुत्रचित् विशेषनियमाः भवन्ति। तत्रैव एतद् भवति, यदा आ प्लस् ए भवति, आ प्लस् ओ भवति, तर्हि तत्र पररूपं भवति। अत्र आ इति पूर्वरूपं भवति, तदनन्तरं पूर्ववर्णः आ इति अस्ति, परवर्णः ए इति अस्ति, द्वयोः स्थाने परवर्णः भवति। तद् कुत्र कुत्र भवति इति तत्र विशेषनियमः अस्ति। तदर्थं द्वित्रिनियमाः सन्ति, तान् नियमान् वयं पश्यामः। तत्र पश्यतु, एकः नियमः एवमस्ति, अवर्णान्तात् उपसर्गात् एकारादौ धातौ परे एकारः भवति। एतत् कामन् नियमः नास्ति, एतद् विशेषनियमः। पररूपसन्धि इति विशेषनियमः। तत्र किं किम् आवश्यकम्? अवर्णान्त उपसर्गः आवश्यकः। पूर्व यदा प्रा पर इत्यादि अवर्णान्त उपसर्गः भवति। तदनन्तरं पुनः तदनन्तरम् एकारादि धातु भवति परे। तर्हि एतयोः द्वयोः अत्र अवर्णान्त उपसर्गः, एकारादि धातु। सो अवर्णान्त उपसर्गः इत्युक्ते अ लास्ट् भवति, ए नेक्स्ट् आदौ भवति। तर्हि एतयोः मध्ये किं भवति? तत्र एकारः इति भवति, आदेशः भवति, एकारः इति भवति। केवलं पररूपं भवति। अत्र पररूपं नाम ए भवति, ए भवति इति कृत्वा पररूपसन्धि इत्युच्यते। इतोपि अस्ति, पश्यतु, ओकारादौ धातौ परे ओकारः भवति। यदि ओकारः अवर्णान्तात् उपसर्गात् एकारादौ धातौ परे एकारः भवति, अवर्णान्तात् उपसर्गात् ओकारादौ धातौ परे ओकारः भवति, पूर्व एकादेशो भवति इति अस्ति। पूर्वपरयोः स्थाने एकादेशः भवति, अर्थात् द्वयोः स्थाने अ अनन्तरम् ए भवति मिलित्वा ए इति एकादेशः, अ अनन्तरम् ओ भवति, तर्हि ओ इति एकादेशः भवति। अत्र पररूपम् आगच्छति इति कृत्वा पररूपसन्धि इति उच्यते। यदा वृद्धेः अयम् अपवादः, अर्थात् अपवादनियमः एषः सामान्यनियमः। व्याकरणशास्त्रं पूर्णम् उत्सर्गनियमेन अपवादनियमेन च प्रवर्तते। एतद् अहं भवन्तम् एवमस्ति, कारणम् आचार्यः द्विधा सूत्राणि रचितवान्। कथम्? एकं तु उत्सर्गनियमाः। उत्सर्गनियमाः इत्युक्ते सामान्यनियमाः इत्यर्थः। सामान्यनियमान् उक्त्वा अनन्तरं विशेषनियमान् कृतवान्, तद् अपवादः इत्युच्यते। तर्हि एवं पूर्णव्याकरणशास्त्रं सामान्यनियमेन उत्सर्गनियमेन च प्रवर्तते। इण्डिविजुवलि न शक्यते, इत्युक्ते प्रत्येकं पदं स्वीकृत्य विवरणं न शक्यते। तेन कारणेन कैटेगराइजेशन इति अस्ति। केचन नियमाः सामान्यनियमाः, केचन नियमाः अपवादनियमाः। एवं सरलतया आचार्यस्य रचनाशैली तद् अस्माभिः अवगन्तव्यं। कारण प्रतिपदपाठः इति तु न शक्यते, प्रतिपदपाठः इति तु न शक्यते कदापि। सामान्य यदा रामः इति पाठयति अकारान्तपुल्लिङ्गशब्दं, तर्हि सर्व अकारान्तपुल्लिङ्गशब्दाः एवमेवं भवन्ति इत्याशयः। यथा रामः तथा कृष्णः, गोविन्दः, बलरामः सर्वे शब्दाः तद्वत् प्रवर्तते इति सामान्यनियमः। अपवादनियमः भवति,
यदा सर्वः इत्यपि अकारान्तशब्दः, परन्तु सर्वः इति शब्दं वयं स्वीकुर्मः, सर्वः सर्वौ सर्वे इति वयं पठामः, सः अपवादनियमः। एवं एवं कुत्रचित् एवं सामान्यनियमैः अपवादनियमैः च मिलित्वा व्याकरणशास्त्रं प्रवर्तते। तत्र अयम् एषः अपवादः नियमः, अपवादनियमः। अग्रे गच्छामः। यदा आ अधिकम् ए, तत्र ए भवति, सर्वत्र न भवति, विशेषनियमः अस्ति। तर्हि तत्र कः नियमः इति पश्यामः। यदा पश्यतु अत्र प्र इति उपसर्गः, प्र इति उपसर्गः, एजते इति क्रियापदं, तत्र धातुः अस्ति, एज इति धातुः अस्ति, ए आदौ अस्ति। तर्हि प्र इत्यस्य अकारः, अस्माकं नियमं भवन्तः स्मरन्तु, किमासीत् नियमः कथमासीत्? अवर्णान्तात् उपसर्गात् एकारादौ धातौ परे, एकारादौ धातौ परे एकारः, पश्यतु अवर्णान्त उपसर्गः एकारादि धातु, तर्हि पश्यतु कथं भवति इति। प्र अकार एकारयोः स्थाने एकारः इति एकादेशः, प्र ए जते, प्रेजते, अकार एकारयोः एवं रूपं भवति, प्रेजते इति रूपं भवति, प्रेजते इति तत्र रूपं भवति। स्पष्टमस्ति एतत्, तत्र अवर्ण उपसर्गः एकारादि धातु। अग्रे गच्छामः, ओकारस्य पश्यामः। अवर्णान्तात् उपसर्गात् ओकारादौ धातौ परे किं भवति इति पश्यामः। तत्र एवमस्ति, उप अधिकम् ओषति इति अस्ति, उपोषति। तत्र पश्यतु, उप अधिकम् ओषति, यदा पश्यतु उप अकार ओकारयोः स्थाने ओकारः, उपोषति इति भवति रूपम्, उपोषति इति रूपं भवति। अ ओ इति तत्र ओकारः भवति। एवं कश्चन नियमः। तत्र केचन विशेषनियमाः अपि सन्ति, अस्यापि अपवादः अस्ति पुनः, ओकारस्यापि अस्यापि अपवादः अस्ति। तत्र किञ्चित् एकारादौ इण् धातौ एध धातौ च परे एकारादि इण् धातु भवति, एति इति प्रयोगः भवति, एध धातु भवति, तत्र पररूपं न। यदा इण् धातु अस्ति, परन्तु इण् धातु अस्ति चेदपि तस्य प्रयोगः एति इत्यादि रूपाणि भवन्ति, ए इति आरम्भः भवति, तर्हि तत्रापि पररूपं नास्ति, वृद्धिः भवति तत्र। यदा पश्यतु उप एति, तर्हि उपेति न भवति, तत्र तत्र उपैति इति भवति। उप प्र एधते इति अस्ति, तत्र प्रेधते प्रैथते इति रूपं भवति, प्रेधते इति न भवति। अत्रापि वस्तुतः तत्र पररूपसन्धि भवितुम् अर्हति, कारणम् उप इति अकारः अस्ति, एति इति एकारः अस्ति, तर्हि ए भवितुम् अर्हति। अत्रापि प्र इति अकारः अस्ति, एध इति एकारः अस्ति, तत्रापि पररूपसन्धि भवितुम् अर्हति, परन्तु तत्र विशेषनियमः तत्र तथा न भवति इति अस्ति। तत्र एत्येतद्यूत्सु इति एकं सूत्रं, तत्र एकः नियमः अस्ति, तेन नियमेन एतद् भवति। एतत् पुनरपि अहं वदामि, केवलम् इदानीं स्मर्तव्यम्, अनन्तरं कालान्तरे एतत् सर्वं प्रयोगेण अस्माकं मुखम् आगच्छति, तत्र चिन्ता न करणीया। एवमेवं केचन पररूपं प्रवर्तते, कुत्रचित् निमित्त अभावेपि कुत्रचित् पररूपं प्रवर्तते, सर्वत्र तादृशानि अपि कानिचन रूपाणि अत्र दर्शयामि। कुत्रचित् यदा निमित्तं किमस्ति पररूपस्य कृते, अवर्णान्तः उपसर्गः, अनन्तरं किमस्ति, अवर्णान्तात् उपसर्गात् एकारादि धातु, अन्यथा अवर्णान्तात् उपसर्गात् ओकारादि धातु। एतद् वस्तुतः पररूपसन्धेः निमित्तं। कुत्रचित् निमित्ताभावेपि भवति, कुत्रचित् निमित्ताभावेपि तत्र भवति। यदा यदा पूर्वोक्तनिमित्ताभावेपि वक्ष्यमाणेषु किं भवति, तत्र तत्र क्षम्यताम्, भवति। यदा उदाहरणाय शक प्लस् अन्धुः इति एकं रूपं, शकन्ध्वादिषु
पररूपं वाच्यम् इति एकं वार्तिकम् अस्ति। शकन्ध्वादिषु पररूपं वाच्यम् इति एकं वार्तिकम् अस्ति। तस्य आधारेण अयं नियमः। अत्र वस्तुतः निमित्तं नास्ति। पश्यतु, अत्र शक इति अकारः अस्ति। अन्धु इति अत्र अन्धुः इति कूपः इत्यर्थः। अन्धुः नाम कूपः। तर्हि शक अन्धुः तत् कुत्रचित् राज्यस्य कूपः स्यात् अथवा विशिष्टप्रकारस्य स्यात्। तर्हि तत्र पश्यतु, शकन्धुः इति पररूपम् अभवत्। तत्र वस्तुतः दीर्घः भवितुमर्हति, सवर्णदीर्घः भवितुमर्हति, अस्ति खलु, परन्तु तथा न भवति। तत्र यद् विशेषशब्दाः, एते सर्वे विशेषशब्दाः। कर्क अन्धुः, कर्कन्धुः इति अस्ति। कर्क अन्धुः, कर्कन्धुः, एते सर्वे समानम्। एतत् पश्यतु, कुल अधिकम् अटा, कुलटा इति शब्दः। हल ईशा, तत्र हलीशा इति शब्दः। अत्र पश्यतु, गुणः भवितुमर्हति। हल ईशा इत्यत्र गुणः भवितुमर्हति। ईकारः अस्ति खलु, अकारात् ईकारः अस्ति, तर्हि गुणः भवितुमर्हति। परन्तु अत्र पररूप एकादेशः भवति। लाङ्गल ईशा, लाङ्गलीशा। मार्त अंडः, मार्तण्डः। सीमा अन्तः, सीमन्तः। केशवेशे इत्यर्थे एव पररूपं। सीमान्तः इत्यत्र तु सवर्णदीर्घः। सीमान्तः इति कश्चन संस्कारः। मनस ईशा, पश्यतु, अत्र किञ्चित् भिन्नमेव आगतं। मनस ईशा, तत्र पश्यतु, तत्र अस् प्लस् ई भवति, तत्र द्वयोः स्थाने केवलम् ई भवति, मनीषा इति भवति। मनसः ईशा मनीषा इति भवति। पतत् अंजलिः, पतत् अंजलिः, अत् प्लस् आ, तत्र आ भवति, पररूप एकादेशः भवति। पतञ्जलिः इति प्रयोगः भवति। अवर्णान्तात् ओतु शब्दे ओष्ठशब्दे च परे पररूपं विकल्पेन भवति समासे एव। यथा पश्यतु, स्थूल ओतुः, स्थूलोतुः, स्थूलौतुः इति रूपद्वयम्। स्थूलशब्दः ओतुः इति शब्दः, मूषकः इत्यर्थे इति मन्ये ओतुः इति शब्दः। स्थूल ओतुः, तत्र पश्यतु, पररूपसन्धिः अपि भवति, विकल्पेन वृद्धिरपि भवति। पररूपं भवति चेत् स्थूलोतुः इति रूपं, वृद्धि भवति चेत् स्थूलौतुः इति रूपं भवति। बिम्ब ओष्ठः इति, बिम्बोष्ठः, बिम्बोष्ठः इति अथर विषये। बिम्ब प्लस् ओष्ठः, बिम्बोष्ठः इति पररूपमपि अस्ति, बिम्बौष्ठः इति वृद्धिरपि भवति तत्र। इति तत्र नियमाः सन्ति। एते विशेषनियमाः। एते कस्य विशेषनियमाः? पररूपसन्धेः विशेषनियमाः। वस्तुतः पररूपसन्धि इत्येव विशेषः, पररूपसन्धि इत्येव विशेषः सर्वत्र न दृश्यते, कुत्रचित् विशिष्टस्थानेषु दृश्यते। तत्र पुनः एते अपवादनियमाः। एतेषां कृते कैटेगराइज कृतवान् अस्ति आचार्यः। गणपाठः अस्ति, तेषु गणेषु ये शब्दाः भवन्ति ते शब्दाः एवं भवन्ति इति अस्ति। अन्यथा भवतां संशयः भवति, महोदय एतत् कथं वयम् अवगन्तुं शक्नुमः? तस्य कृते गणपाठः इति कश्चन भागः अस्ति व्याकरणस्य। गणपाठे आचार्यः बहून् शब्दान् एवं स्थापितवान् अस्ति, एतेषां प्रयोगे एवं भवति इति तद् अवगन्तव्यम् अस्माभिः। परिचयार्थम् उपस्थापितवान्। अत्र शकन्त्वादिषु पररूपं वाच्यम् इति तत्र अस्ति। इतोपि कश्चन एकः नियमः अस्ति, तमपि दृष्ट्वा वयम् अग्रे गच्छामः। विशेषशब्दान् दर्शयामि अहम्। अयम् एकः विशेषनियमः। अ अथवा आ अधिकम् ओ अथवा आङ् यदि भवति, तत्र कथं भवति इति पश्यामः। तत्र पश्यतु, यदा तत्र विशेषनियमः अस्ति। आ अधिकम् ओ अथवा आङ् इति भवति, आङ् उपसर्गः।
यदि भवति तत्र कः नियमः इति पररूपसन्धिविषयः एव। अकारान्तात् आकारान्तात् वा शब्दात् ओम् इति परे ओकारः भवति। ओम् इति परे ओकारः भवति। कथं भवति इति अहम् उदाहरणेन दर्शयिष्यामि। ओम् इति परे ओकारः भवति। अनन्तरम् आङ् इति परे तु तत्र किं भवति? आङ् इति उपसर्ग एव भवेत्। आङ् इति उपसर्ग एव भवेत्, अन्यत् न भवति। तत्र आ इ ए भवति। अत्र आ इ ए भवति। उदाहरणेन किञ्चित् स्पष्टं दर्शयामि। आ प्लस् एतत् पश्यतु, पूर्वपरयोः स्थाने एकादेशः। यथा अकारान्तात् आकारान्तात् वा शब्दात् किं भवति? ओम् इति परे ओकारः भवति। आ इति परे तु आङ् इति उपसर्ग एव भवति, अन्य शब्दः न। आङ् इति उपसर्गः भवति, तर्हि तत्र एकारः भवति। अनन्तरं किमस्ति? आ प्लस् इ एकारः भवति, आ प्लस् उ ओकारः भवति। पूर्वपरयोः स्थाने एका प्रक्रियायाम् अहं दर्शयामि। वृद्धि पश्यतु, अत्र आ प्लस् आ ओम् कथं भवति इति पश्यतु। शिवाय ओम् नमः इति उदाहरणं। शिवाय ओम् नमः इति एकम् उदाहरणं तत्र अस्ति। कथं भवति इति पश्यामः। शिवाय ओम् अनन्तरं नमः इति भवति। शिवायोम् नमः इति भवति तत्र रूपं। शिवाय ओम् नमः। तत्र अकार ओकार केवलम् ओकार एव अवशिष्यते। ओकार एव अवशिष्यते। शिवायोम् नमः इति भवति। पश्यतु, आ प्लस् ओम्, ओम् इति मकारः भिन्नः, आ प्लस् ओ इत्येव अवशिष्यते। ओ इत्येव अवशिष्यते। पश्यतु, तेन किं भवति? शिवायोम् नमः इति भवति। का प्लस् ओम् इति वदति, का ओम् इति वदति। का ओम् इति अपरम् उदाहरणं। तत्रापि एवं पश्यतु, कोमिति इति भवति। कोमिति इति भवति। तर्हि एवं विशेषनियमाः सन्ति। अत्रापि पश्यतु, आकारः तदनन्तरम् ओम् इति ओकारः, तयोः द्वयोः स्थाने पररूपः जातः, केवलं कोमिति वदति इति को इति भवति। आ ओ प्लस् ओ ओम् इति भवति। पुनरपि अहं वारं वारं सूचयामि, यत् सर्वं विशेषनियमाः सर्वत्र अप्लिकेबल् नास्ति। शिव इति शब्दः, आ इति उपसर्गः, इहि इति प्रयोगः। तत्र आ प्लस् इहि पश्यतु, शिव प्लस् ए, शिव प्लस् ए, आ इहि, आ प्लस् इ ए अभवत्, हि अभवत्, तर्हि एहि इति भवति। तर्हि गुणसन्धि भवति। तत्र पश्यतु, शिव प्लस् एहि, अत्र एकारे आङ्त्वमस्ति इति विभावनीयम्। अत्र यः एकारः अस्ति सः वस्तुतः आङ् अस्ति, आङ् उपसर्गः अस्ति एकारः। तर्हि अत्र शिवेहि, शिवा प्लस् ए प्लस् हि, शिवेहि, शिवैहि इति न भवति, पररूप एकादेशः भवति। अहं पुनरपि एकवारं दर्शयामि। अत्र अकारः शिव इत्यत्र, आङ् इति उपसर्गः, इहि इति क्रियापदं। तर्हि शिव, आ प्लस् इ ए भवति, तदनन्तरं यः हि इति इकारः, एहि इति भवति, गुणसन्धि भवति। एवं शिव एहि इति भवति। अत्र शिवैहि इति न भवति, शिव हि शिवेहि इति भवति। इति अत्र प्रयोगः भवति। इति महोदय, अवदतु, पृच्छतु महोदय। महोदय, इहि इति शब्दस्य को अर्थः? एति इति, शिव इहि एहि आगच्छतु इत्यर्थे भवति। अस्तु अस्तु, धन्यवादः। सदा आ इहि, अस्तु, सदा एहि गुणः। पश्यतु, सदा एहि सदेहि इति भवति। पश्यतु, सदेहि, सदैहि इति न भवति। इति कश्चन एकः अपरः विषयः। इतोपि एकः विषयः अस्ति। अहम् इदानीं तं विषयम् इदानीं किञ्चित् स्किप् करिष्यामि। प्रकृतिभावविषयात् गमनात् पूर्वं वयम् एतस्य किञ्चित् पररूपसन्धिविषये अत्र कथं तत्र रूपाणि भवन्ति इति किञ्चित् भवताम् इतोपि किञ्चित् सारल्येन किञ्चित् वक्तुं, किञ्चित् अत्र अन्य उदाहरणानि अपि सन्ति।
अत्र पश्यतु, अत्र यदा स्पष्टं लिखित भवन्तः जानन्ति, अत्र एक एनिमेशन् वयं पश्यामः। पश्यतु, प्रा इदानीं दृष्टं तत् अस्माभिः, प्रा एजते, अनन्तरं पश्यतु आ ए एकारः भवति, तर्हि प्रेजते इति रूपं भवति, तत्र प्रेजते इति रूपं भवति। अपरम् ओकारस्य अपि वयं पश्यामः, यदा उप ओषति तत्र अकार ओकारः तयोः द्वयोः स्थाने ओकारः भवति। ओकारः भवति चेत् यदा उ आ ओषति इति अस्ति, तत्र ओकारः भवति, ओषति इति भवति, इति प्रयोगः भवति। तत्र एवं तस्य प्रयोगः भवति। पूर्ववर्णः अकारः उपसर्गे, परवर्णः एकारः धातौ अथवा ओकारः, आदेशः एकारः भवति अथवा ओकारः भवति। उदाहरणानि अस्माभिः दृष्टानि। तत्र एवमस्ति नियमः तस्य। एतद् अस्माभिः इदानीं दृष्टानि। रैट्। अत्र पररूपसन्धिविषये किञ्चिदेवम् अस्ति। प्रा एजते एतानि रूपाणि अहं दर्शितवान्, भवन्तः दृष्टवन्तः। शक अन्तुः, कर्क अन्तुः, कुल अट कुलट इत्यादि उदाहरणानि दृष्टवन्तः। हल ईशा, हलीशा, लाङ्गल ईशा, लाङ्गलीशा, शिवायेहि शिवेहि, एतत् सर्वम् अस्माभिः इदानीं चर्चितवन्तः। यदा पश्यतु, अत्र शिवाय ओं नमः इति, शिवाय ओं नमः, शिवाय अ ओ, एवम् अत्र नियमः भवति। मनस ईशा इत्यादि उदाहरणानि वयं दृष्टवन्तः। एवं पररूपसन्धि इति विषयः अत्र इदानीम् अहम् अत्र समापयामि। तत्र वयं पश्यामः इदानीम् अग्रिमः विषयः अस्ति प्रकृतिभावः इति विषयः। प्रकृतिभावसन्धि इति अग्रिमः विषयः। तर्हि पररूपसन्धि इदानीम् अत्र सम्पन्नं। प्रकृतिभावः इत्युक्ते किमस्ति? प्रकृतिभावः इत्युक्ते वयम् आदौ चर्चां कृतवन्तः, यत्र निमित्तं भवति सन्धि भवितुं, निमित्ते सत्यपि सन्धिकार्य अभावः प्रकृतिभावः इत्युच्यते। निमित्ते सत्यपि सन्धिकार्य अभावः प्रकृतिभावः। निमित्तं भवति, यदा गुणः भवितुं निमित्तं भवति, अथवा वृद्धिः भवितुं निमित्तं भवति, अथवा अन्य कोऽपि सन्धिः भवितुं निमित्तं भवति। परन्तु निमित्तं भवति चेदपि तत्र किं न भवेत्? तत्र सन्धि न भवेत्, सन्धिकार्यं न भवति। तत् प्रकृतिभावः इत्युच्यते। कुत्रचित् भवन्तः तद् टेक्स्ट् यथा पठनकाले भवन्तः द्रष्टुं शक्नुवन्ति। यथा पश्यतु, स्वभावेन अवस्थितिः प्रकृतिभावः इत्युच्यते। स्वभावेन इति यथा पूर्वं, स्वभावेन इत्युक्ते प्रकृत्या इत्युक्ते स्वभावेन, अनन्तरं भावः इत्युक्ते अवस्थितिः। तत्र वस्तुतः यथा पश्यतु, हरि एतौ इति उदाहरणं पश्यतु। हरि एतौ इति अस्ति। अत्र पश्यतु, ईकारः अस्ति, तदनन्तरम् एकारः अस्ति। तत्र इको यणचि इति नियमः भवितुम् अर्हति। अर्थात् इकः स्थाने यण् भवितुम् अर्हति, इकारस्य स्थाने यकारः भवितुम् अर्हति। तर्हि तदेव उक्तं, यणः निमित्तस्य सद्भावे अपि यण् न प्रवर्तते। अत्र यण् न भवति। यण् किमर्थं न भवति? विशेषनियमः अस्ति एषः। तर्हि यत्र निमित्ते सत्यपि सन्धिकार्याभावः प्रकृतिभावः इत्युच्यते। हरि एतौ इत्येव प्रयोगः भवति। हरिः हरि, हरिः हरि, एतौ हरि इति, द्वौ हरि इति, एतौ हरि इति प्रयोगः भवति। तत्र हर्येतौ इति प्रयोगः न भवति। तर्हि एकं प्रश्नः भवति इदानीं, कुत्र कुत्र एवं भवति? कुत्र कुत्र प्रकृतिभावः भवति? प्रकृतिभावस्य कः नियमः? प्रकृतिभावः कुत्र कुत्र भवति इति चेत् तदर्थमपि नियमः अस्ति। तत्र किमस्ति? प्रथमं, पदान्ते विद्यमानानाम् अ आ इ ई उ ऊ ऋ इत्येतेषाम् अकः इति, अकः इत्युच्यते। अ आतः ऋ पर्यन्तं। ऋकारे परे
प्रकृतिभावः विकल्पेन भवति। प्रकृतिभावः विकल्पेन भवति। नियमः अकः ऋत्यकः इति एकं सूत्रमस्ति। ऋत्यकः इति अयम् एकः नियमः। यदा भवन्तः इच्छन्ति नोट् कृत्वा स्थापयितुं शक्नुवन्ति। तत्र ऋत्यकः इति अस्ति सूत्रम्। न दृश्यते तत् कथं न भवति। अस्तु नाम भवन्तः नोट् कृत्वा स्थापयन्तु। ऋत्यकः इति भवतां पुस्तके तत्र अस्ति। ऋत्यकः इति सूत्रमस्ति। पेज् नम्बर् 28 भवतां सन्धि इति पुस्तकम् अस्ति चेत् तत्र दृश्यते। अत्र तु तद् इदानीं सर्च् कर्तुं महान् समयः भवति। तत्र एवमस्ति। ऋत्यकः इति पदान्ते अकः भवति, अक् भवति। इत्युक्ते अ आ इ ई उ ऊ ऋ भवति। तस्मात् ऋकारे परे एवं नियमः भवति। पुनः द्वितीयः नियमः तत्र किं भवति? प्रकृतिभावपक्षे सति दीर्घस्वरे सः ह्रस्वः भवति। यत्र प्रकृतिभावः भवति अनन्तरं दीर्घस्वरः अस्ति अन्ते। यदा आ इ उ इत्यादि दीर्घस्वरः भवति चेत् सः ह्रस्वः भवति। समासेपि प्रकृतिभावोऽयं प्रवर्तते। समासेपि प्रकृतिभावः भवितुम् अर्हति। पुनः अपरः नियमः कः अस्ति? पदस्य अन्ते विद्यमानस्य इकः, इकः इत्युक्ते इ उ ऋ लृ असवर्णे अचिपरे अर्थात् इकः भिन्ने अचिपरे अर्थात् इ उ ऋ लृ त्यक्त्वा अन्य स्वरे परे यणादेशः विकल्पेन भवति। तत्र यणादेशः विकल्पेन भवति। उदाहरणेन स्पष्टं भवति। यण अभावे प्रकृतिभावः भवति। तत्रापि इको असवर्णे शाकल्यस्य ह्रस्वश्च इति एकः नियमः भवतां पुस्तके अस्ति। 28 इको असवर्णे शाकल्यस्य ह्रस्वश्च। शाकल्य इति आचार्यः, तस्य पक्षे अस्ति नियमः। इको असवर्णे शाकल्यस्य ह्रस्वश्च। समासे तु नायं प्रकृतिभावः। अयं प्रकृतिभावः समासे न भवति। पश्यामः वयं। यदा पश्यतु उदाहरणं पश्यामः। उदाहरणेन इतोपि राजा इति एकः शब्दः। राजा इति शब्दात् ऋषि इति अपरः शब्दः। तर्हि राजा इति आकारान्त शब्दः, ऋषि इति ऋकारादिशब्दः। ऋकार आदिशब्दः तत्र एवमस्ति। राजा इति आकारान्त शब्दः, ऋषि इति ऋकारादिशब्दः। तर्हि किं भवति? राजर्षिः इति भवति। पश्यतु अत्र आकारान्तशब्दस्य ह्रस्वः जातः, अनन्तरं प्रकृतिभावः। पूर्वमुक्तं खलु अस्माकं नियमः कः आसीत्? अस्माकं नियमः आसीत् तत्र एकनिमेषं पश्यतु। प्रकृतिभावपक्षे दीर्घस्वरे सः ह्रस्वः भवति। दीर्घस्वरे सः ह्रस्वः भवति। अयं नियमः अत्र प्रवृत्तः। पश्यतु राजा इति दीर्घस्वरः, सः ह्रस्वः जातः। राज ऋषि राजर्षि। तदनन्तरं पश्यतु एवं तत्र वैकल्पिकनियमः एषः। वैकल्पिकनियमः इति पक्षद्वयं। राज ऋषिः इत्यपि प्रयोगः भवति, राजर्षिः इत्यपि प्रयोगः भवति। गुणः भवति चेत् राजर्षिः, गुणः नास्ति चेत् राज ऋषिः इत्येव भवति। पश्यतु इदं समस्तपदं। यदा राजऋषिः इति भवति, यदा वयं तत्र पश्यामः समस्तपदं भवति चेत् राजर्षिः इति भवति। पश्यतु अत्र गुणः भवति। तद् गुणसन्धिः अस्ति। वसन्त ऋतुः, वसन्त अकारान्त शब्दः, ऋतुः इति ऋकारादि। तर्हि वसन्त ऋतुः इति भवति। तत्रापि एवं भवति। वसन्त ऋतुः इति भवति। वसन्त ऋतुः इति प्रकृतिभावः भवति, अन्यथा वसन्तर्तुः इति गुणसन्धिः भवति। इत्युक्ते विकल्पद्वयं वा? न, एक एव विकल्पः। वसन्त ऋतुः न तत्तु प्रकृतिभावः एव। तत्र केवलं समीपं स्थापितवान्, तत्र प्रकृतिभावः एव अस्ति खलु। तत्र सन्धिः नास्ति। सन्धिः नास्ति वा?
अकार ऋकारः भिन्नं भिन्नं भवति। वर्षा ऋतुः पश्यतु, वर्षा ऋतुः, वर्ष ऋतुः इति भवति, वर्षर्तुः इति गुणः अपि भवति। तत्र आकारः भवति, आकारः भवति चेत् तस्य ह्रस्वः भवति, आकारस्य ह्रस्वः भवति। महोदय तत्रैव संशयः, इदानीम् अन्ते अन्तिमे वर्षर्तुः एव सम्यक् वा इति प्रश्नः। वर्षर्तुः गुणः इति यत्र अस्ति तत्र वर्षर्तुः इत्येव भवति। मम भवतः संशयः न अवगतः। न, वर्ष ऋतुः इति अशुद्धं वा इति प्रश्नः। वर्ष ऋतुः सन्धि अग्रे न भवति महोदय, तत्र प्रकृतिभावः तत्रैव, सन्धि न अग्रे भवति। प्रकृतिभावः एतत्, प्रकृतिभावः पूर्वमस्ति, तत् प्रकृतिभावः, वर्षर्तुः इति गुणः। न महोदय, सः वदतु तत्र वर्षा ऋतु इति आगति वा? द्वयोः अपि समीचीनौ इति अस्ति। एतत् वर्ष ऋतुः अपि वक्तुं शक्नुमः, वर्ष ऋतुः अपि वक्तुं शक्नुमः खलु महोदय? विकल्पेन तत्र वर्ष ऋतुः अहं दर्शयामि एकनिमेषं पश्यतु। इदानीं पश्यतु, एवं शब्दः अस्ति अस्माकं हस्ते, सत्यं खलु? एवं शब्दः अस्ति, रैट्? एतत् स्पष्टमस्ति, एवं शब्दः अस्ति, एतदेव आसीत् अस्माकं विषयः। एकनिमेषः, एवमस्ति खलु? वर्षा ऋतुः इति अस्ति, वर्षा ऋतुः इति अस्ति, रैट्? दीर्घः अस्ति अत्र, वर्षा ऋतुः इति अस्ति। एकनिमेषः। तर्हि अत्र प्रकृतिभावः भवति। प्रकृतिभावः भवति चेत् किं भवति? आकारस्य ह्रस्वः भवति, दीर्घ आकारस्य ह्रस्वः भवति। तर्हि किं भवति? वर्ष इति भवति। तदनन्तरं कः वर्णः भवति? ऋतुः इति भवति, ऋतुः इति भवति। एवं भवति इति एकं रूपं। स्पष्टम्? इति एकं रूपम् अभवत्। आम् आम्, अत्र संशयः नास्ति। एतद् भवन्तः मिलित्वा अपि लेखितुं शक्नुवन्ति, पृथक् अपि लेखितुं शक्नुवन्ति। तत्र यदि एवं करोति चेदपि प्रकृतिभावः एव, अत्रापि प्रकृतिभावः एव। किमर्थं प्रकृतिभावः एव? कारणं तत्र योजितं नास्ति खलु, पृथक् अस्ति खलु। तद् एवमपि लेखितुं शक्नुवन्ति, एवमपि लेखितुं शक्नुवन्ति। एतदवगतम्। इदानीम् अग्रे, इदानीम् एषः नियमः वैकल्पिकः नियमः। वैकल्पिकः नियमः, अत्र गुणः अपि भवितुमर्हति। गुणः भवति चेत् किं भवति? वर्ष इति भवति। अकार ऋकारयोः स्थाने अर् इति भवति। सत्यं खलु? सत्यं, गुणसन्धि सत्यम्। एवं भवति। अहं पश्यामि, वर्ष इति, वर्ष इति अस्ति, वर्ष इत्यस्य वर्ष इति भवति। अनन्तरम् अकार ऋकारयोः मिलित्वा किं भवति? अर् इति भवति। तदनन्तरम् अन्तिमः वर्णः अस्ति, तत्र एक इतोपि वर्णः तुः इति अस्ति, रैट्? इदानीं किं भवति? एतद् वयं योजयामः चेत् संहिता भवति चेत् वर्षर्तु इति भवति, रैट्? सत्यं ज्ञातम्? सत्यम्। आं महोदय। वर्ष अरे एकनिमेषः, वर्ष अरे वर्षरे वर्षऋतु वर्षर्तु इति भवति, गुणः भवति। इदानीं भवान् वदतु, भवतः कुत्र संशयः? विकल्पद्वयमस्ति। विकल्पद्वयमस्ति, तत्तु अस्ति एव, विकल्पद्वयं तु अस्ति एव। अर्थात् प्रकृतिभावः अपि भवति, गुणः अपि भवति। सो अत्र वर्षा अस्ति, वर्षा वर्षः भवति प्रकृतिभावेन। सत्यं सत्यं।
कारण अहं पूर्वम् उक्तवान् यदि आकारान्त दीर्घस्वरः भवति चेत् सः प्रकृतिभावे ह्रस्वः भवति इति उक्तवान्। ह्रस्वः भवति। श्रीराम भवतः संशयः परिहृतः? हरि ओम्। नमस्ते। भवतः संशयः परिहृतः वा इति मम आम् आम् प्रश्नः। इदानीं स्पष्टं सत्यं। तर्हि भवतः मुखे प्रसन्नता न दृष्टा, तेन कारणेन वारं वारं पृच्छन् अस्मि। क्षम्यतां क्षम्यतां, इदानीं स्पष्टमस्ति। अस्तु किञ्चित् ब्रेक् अभवत्, इदानीं अग्रे स्पष्टं। गच्छामि। कारण कस्यापि संशयः मम एकः संशयः वर्तते महोदय, क्षम्यताम्। समस्तपदे सति प्रकृतिभावः अनिवार्यः भवति वा? न न, अनिवार्यः नास्ति, अनिवार्यः नास्ति। तत्रापि वैकल्पिकमस्ति। एवम् अग्रे गच्छामः। दधि ऋते, तर्हि तत्र दधि ऋते इत्यत्र उभयतापि भवति। दधि ऋते इत्यपि भवति, दध्यृते इत्यपि भवति। यणादेशः अत्र यणादेशः। स्त्री ऋणम् इति अस्ति, पश्यतु। स्त्री ऋणम्, स्त्री इति पूर्वशब्दः, ऋणम् इति उत्तरशब्दः। तर्हि स्त्री इति ह्रस्वः भवति, तदनन्तरं ऋणम् इति भवति। स्त्री ऋणम् इति एकं रूपं भवति, अनन्तरं यणादेशः भवति स्त्रीणम् इति अपरं रूपं भवति। महोदय स्त्री ऋणम् इति समस्तपदं कथं भवति? समस्तपदं वा? एतत् सन्धिविषयः, सर्वत्र नास्ति, सन्धिविषयः एषः, अत्र समासः नास्ति। सन्धि। स्त्रीऋणम् इति। गुरुऋणम्, गुरुऋणम् इति रूपं भवति, अनन्तरं गुर्वृणम् इति रूपं भवति। वधूऋणम्, वधु इति ह्रस्वः भवति, तदनन्तरं वधूऋणम् इति रूपं भवति। वध्वृ, एतत् सर्वं यण् अनन्तरं प्रकृतिभावः, वैकल्पिकम्, आप्षनल्। अर्थात् यण् अपि भवितुमर्हति, प्रकृतिभावोऽपि भवितुमर्हति। पितृ इति शब्दः, पितृऋणम्, पितृऋणम् इति सवर्णदीर्घः भवति, एकं रूपं। पितृऋणम् इति प्रकृतिभावः। एवं केचन नियमाः तत्र सन्ति। इतोपि केचन नियमः अस्ति, पश्यामः कतिचन अन्य उदाहरणानि। दधि अत्र इति अस्ति। दधि अत्र, यदा वस्तुतः वयं जानीमः दध्यत्र इति तु यणादेशः तु भवत्येव, परन्तु अत्रापि एवमस्ति। दधि अत्र इत्यत्र रूपं द्वयं भवति, इ अनन्तरम् अ। तत्र दध्यत्र इति भवति, दध्यत्र इति रूपं भवति। चक्री अत्र इति एकं रूपमस्ति, तत्र चक्री अत्र इति चक्रेत्र इति भवति। विशेषनियमाः वारं वारम् अहं तदेव वदामि, यदा सर्वत्र एवं भवेत् इति नास्ति। इतोपि कुत्र प्रकृतिभावः भवति इति, प्लुत प्रकृतिभावः इति अस्ति। प्लुत इति वयं जानीमः, त्रिमात्रा अथवा ततोपि अधिककालं यस्य उच्चारणं भवति तत्र प्लुतम् इत्युच्यते। ह्रस्व दीर्घ प्लुतम्, ऊकालोच् ह्रस्व दीर्घ प्लुतः इति वयं पूर्वं पठितवन्तः। तत्र अयं नियमः अस्ति। प्लुतस्य, प्लुतवर्णः यत्र भवति, प्लुतस्वरः, प्लुतस्य स्वरे परे नित्यं प्रकृतिभावः भवति। तर्हि प्लुतः कुत्र प्रयोक्तव्यः इति शास्त्रेणैव ज्ञातव्यं। तत्र किमस्ति, सर्वत्र प्लुतस्य प्रयोगः न भवति, कुत्रचित् दूरात् सम्बोधने भवति, तादृश भिन्न भिन्न सन्दर्भाः भवन्ति, तत्रैव प्लुतसंज्ञा भवति। यदा कोऽपि आह्वयति, देवदत्ता अत्र आगच्छ यदि कमपि सम्बोधनं कृत्वा वदति, देवदत्ता इति आह्वयति, दूरात् आह्वयति चेत् तत्र प्लुतसंज्ञा भवति। यदा रामा इति देवदत्ता इति, अर्थात् स्वर मात्रात्रयं भवति। तत्र मिनिमम् ह्रस्वः एकमात्रा भवति खलु, दीर्घः द्विमात्रा भवति,
अनन्तरं प्लुते तु त्रिमात्रा वा ततोपि अधिकं भवति एवं प्लुतः कुत्र प्रयोक्तव्यः इति शास्त्रेणैव ज्ञातव्यं प्लुतविधायकानि सूत्राणि अपि बहूनि सन्ति तेषु एकस्यैव अर्थः अत्र दीयते इति दूरात् इदानीम् अहम् उक्तवान् दूराद्धूते च इति सूत्रम् इति नियमः अस्ति दूराद्धूते च दूरात् हूते च दूरात् संबोधने यद् वाक्यं तस्य वाक्यस्य अन्तिमः स्वरः किं भवति तस्य वाक्यस्य अन्तिमः स्वरः प्लुतः भवति व्यञ्जनान्तं चेत् व्यञ्जनात् पूर्वस्थितः प्लुतः भवति यदि एकः शब्दः आह्वयति आह्वानकाले अन्तिमः वर्णः यदि व्यञ्जनं भवति चेत् तस्य पूर्ववर्णः यः स्वरः भवति तस्य प्लुतः भवति वाक्यस्य अन्ते यत्र संबोधनं भवति तत्रैव अयं प्लुतः प्लुतः वाक्यसम्बन्धी इति स्मरणीयम् प्लुतं केवलं पदसम्बन्धी विषयः न प्लुतः वाक्यसम्बन्धी इति स्मरणीयम् एतस्मिन् विषये अधिकज्ञानाय वैयाकरणसिद्धान्तकौमुद्याः सन्धिप्रकरणम् इति भागः पठनीयः तदनन्तरं पश्यामः प्लुतप्रकृतिभावस्य उदाहरणं पश्यामः पश्यतु कश्चन आह्वयति कृष्णम् आगच्छ कृष्णा इति आह्वयति अत्र गौश्चरति गावः अत्र चरन्ति कृष्णा आगच्छ आगच्छ कृष्णा इति अस्ति अन्तिममस्ति कृष्णशब्दः आह्वानमस्ति निमन्त्रणमस्ति अत्र आह्वयति तर्हि तत्र प्लुतः तत्र प्लुतं दर्शयितुं तत्र त्रि इति लिखति सर्वदा पुस्तकेषु कुत्रचित् एवं शब्दं कृत्वा तस्य अन्ते स्वरात् परं त्रि इति दृश्यते तर्हि भवता अवगन्तव्यम् अत्र निर्देशः प्लुतनिर्देशः कारण वयं दीर्घस्य कृते एकं लाइन वयं कुर्मः खलु आ इति कर्तुं परन्तु प्लुतस्य कृते तथा नास्ति प्लुतस्य कृते यदा यदा वयं पश्यामः तत्र एवमस्ति एवं करोति चेत् एवं करोति चेत् दीर्घः भवति न एकवर्णेन सह एतद् योजयति दीर्घः भवति परन्तु प्लुतं दर्शयितुं तत्र पुनः द्विवारम् एतत् करोति चेत् प्लुतः न भवति द्विवारम् एतत् करोति चेत् प्लुतः न भवति तस्य कृते किं करणीयं भवति त्रि इति लेखनीयमेव भवति अन्य उपायः नास्ति यदा तत्र यदा तेन किं कुर्मः यदा आ इति लिखितम् आ इति लिखित्वा पुनः त्रि इति करोति तर्हि अवगन्तव्यं त्रिमात्रिकः अकारः अत्र त्रिमात्रिकः अकारः इति ज्ञातव्यम् अस्माभिः येनापि केनापि स्वरेण सह यदा त्रि करोति तर्हि त्रिमात्रिकः स्वरः इति अस्माभिः ज्ञातव्यम् तर्हि अग्रे महोदय परन्तु सम्बोधनायां ह्रस्व अकारः एव भवति खलु विषये दूरात् सम्बोधने इति अहम् उक्तवान् केवल सम्बोधनं नास्ति दूरात् सम्बोधने समीपे नास्ति दूरात् दूरे तिष्ठति कृष्णः किञ्चित् दूरे अस्ति चेत् तम् आह्वयति वयं पश्यतु एतत् सर्वं किमस्ति भवन्तः अस्माकं नेचुरल् लैफ् मध्ये अपि वयम् एकवारं पश्यामः यः पार्श्वे कृष्णः तिष्ठति इति चिन्तयतु वयं किं हे कृष्ण इति वदामः ह्रस्वस्वरः भवति हे कृष्ण पर्याप्तं कारणं सः पार्श्वे अस्ति यदि कृष्णः दूरे तिष्ठति चेत् वयं कथं वदामः कृष्ण कृष्ण इति वदति चेत् कः कृष्णः शृणोति भो कृष्णा इति करणीयं भवति तदेव सः शृणोति तावत्पर्यन्तं तस्य ध्वनिः गच्छति न अन्यथा कथं भवति तस्मात् प्लुतः तत्र भवति दूरात् सम्बोधने इति आचार्यः पूर्वम् उक्तवान् पश्यतु स्पष्टं स्यात् इदानीं तर्हि अत्र प्रकृतिभावः भवति अत्र सवर्णदीर्घः न भवति आगच्छ कृष्णा अत्र गौश्चरति आगच्छ कृष्णा अत्र गौश्चरति पश्यतु गच्छ गौरी असौ तत्र अस्ति गच्छ गौरी असौ तत्र अस्ति एवमेव तत्र भवति गच्छ गौरी तत्र अस्ति इति एवं भवति
इतोपि तिष्ठ वधू इति अस्ति। तिष्ठ वधू एषाप्य आगच्छति। तिष्ठ वधू एषाप्य आगच्छति। कथमस्ति? तिष्ठ वधू एषाप्य आगच्छति इति प्रकृतिभावः। इतोपि अन्ये शृणु हरे अत्र इयं गोपी। शृणु हरे अत्र इयं गोपी। शृणु हरे अत्र इयं गोपी प्रकृतिभावः। सर्वं प्रकृतिभावः। पश्य गुरो एष मां ताडयति। पश्य गुरो एष मां ताडयति। पश्यतु, पश्य गुरो एष मां ताडयति प्रकृतिभावः। एवम् एते इतोपि एकमस्ति प्रगृह्य प्रकृतिभावः इति। तद् अन्तिममत्र। प्रगृह्य प्रकृतिभावः इत्युक्ते प्रगृह्य इति एका संज्ञा अस्ति, एकं टेक्निकल् टर्म् अस्ति। तद् यदा उदाहरणाय ईकारान्त ऊकारान्त द्विवचनं प्रगृह्यम् इति नियमः अस्ति। ईदूदे द्विवचनं प्रगृह्यम् इति कश्चन नियमः। ईदूदे द्विवचनं प्रगृह्यम्। प्रगृह्यं कुत्र कुत्र भवति? एका संज्ञा अस्ति ईदूते। पश्यतु अत्र ईदूते द्विवचनं प्रगृह्यम् इति अस्ति। अर्थात् द्विवचनस्य दीर्घ ईकारान्तं दीर्घ ऊकारान्तं तथा एकारान्तं रूपं प्रगृह्य संज्ञकं भवति इति एक संज्ञा अस्ति, टेक्निकल टर्म् अस्ति। तदेक मार्किंग अस्ति। यदा यदा हरि इति शब्दः, हरि हरिः हरि हरयः, तत्र हरि इति शब्दः द्विवचनमस्ति, दीर्घ ईकारान्तम् अस्ति। गुरु इति शब्दः, गुरुः गुरु गुरवः, तत्र गुरु इति ऊकारान्तम् अस्ति, द्विवचनम् अस्ति। एतादृश शब्दाः यदा द्विवचन शब्दाः प्रगृह्यम् इत्युच्यन्ते। एतस्य नाम प्रगृह्यम् इति वदति। एतत् सूत्रम् अस्माभिः स्मरणीयम्। ईदूतेत् द्विवचनं प्रगृह्यम् इति सूत्रम्। एतद् कौमुद्याम् अस्ति एतत् सूत्रम्। तर्हि अत्र पश्यतु, अत्र पश्यतु, हरि इति प्रथमाद्वितीयवचनं हरि। साधु शब्दस्य प्रथमाद्विवचनं साधु। तदनन्तरं माला शब्दस्य प्रथमाद्विवचनं माले, एकारान्त शब्दस्य उदाहरणं माले। द्विशब्दस्य प्रथमाद्वितीया द्विवचनं द्वे। पच धातोः लट्लकारस्य द्विवचन रूपाणि पचेते, पचेथे, पचावहे, एते सर्वे द्विवचन शब्दाः भवन्ति। तर्हि एतेषां प्रगृह्य संज्ञा भवति। प्रगृह्य संज्ञा भवति चेत् किं भवति? तत्रापि प्रकृतिभावः भवति। यत्र प्रगृह्य संज्ञा अस्ति तत्रापि प्रकृतिभावः भवति। उदाहरणाय वयं पश्यामः। पश्यतु, प्रगृह्यस्य स्वरे परे नित्यं प्रकृतिभावः भवति। प्रगृह्यस्य स्वरे परे नित्यं प्रकृतिभावः भवति। प्रगृह्यं नाम काचन संज्ञा। इदं च प्रगृह्यं कुत्र प्रवर्तते इति शास्त्रेणैव ज्ञातव्यम्। एतत् सर्वम् एक अड्वर्टैस्मेण्ट् अस्ति। किमर्थं? भवन्तः सर्वे शास्त्राध्ययनं कुर्वन्तु इति। तदेक सस्पेन्स् अस्ति। कारणम् एतदहं वदामि उपविश्य, तर्हि भवतां स्वाभाविकसंशयः भवति, भवान् कुतः एतत् सर्वं वदति? एतत् सर्वं शास्त्रे उक्तमस्ति, स्पष्टं ब्लाक् अण्ड् वैट् मध्ये उक्तमस्ति, कोऽपि संशयः नास्ति। तद् अग्रे अस्माभिः पठनीयम्। केषाञ्चन सूत्राणाम् अर्थः सङ्गृह्यते। यदा ईकारान्तम् ऊकारान्तम् एकारान्तं च द्विवचनं प्रगृह्यं भवति। अहम् इदानीं प्रतिपादितवान्। अमि इत्यस्य ईकारः प्रगृह्यः भवति। ओकारान्तम् अव्ययम् आ इत्यव्ययं च आङ् आ इति द्वे स्तः। तयोर्मध्ये आ इत्यव्ययमेव। आङ् इत्यपि अव्ययमस्ति, आ इत्यपि अस्ति। तत्र केवलम् आ इति अव्ययं प्रगृह्यं भवति। पश्यामः प्रगृह्य प्रकृतिभावः। यदा पश्यतु, कवि इति शब्दः, कवि एतौ, कवि इति शब्दः, कविः कवि कवयः, कवि इति द्विवचनम्, इ अन्ते अस्ति। तर्हि प्रगृह्य संज्ञा अस्ति। प्रगृह्य संज्ञा अस्ति चेत् किं भवति? अत्र यण् न भवति, अत्र कवि एतौ इत्येव भवति। अत्र यण् न अत्र यण्। गुरु इमौ,
गुरु इमौ, गुरु इति द्विवचनं, गुरु इति द्विवचनं, ऊकारान्तः। पश्यतु, गुरु इमौ इत्येव भवति, न अत्र यणादेशः। लते एते, लते एते, लते इति स्त्रीलिङ्गशब्दः, लता लते लताः एकारान्तं, तत्र द्विवचनं, तत्र किं भवति प्रगृह्यसंज्ञा एते, एषा एते, लता एते, न अत्र यान्तादेशः, यान्तादेशः अयादेशः न भवति। पचेते इमौ, पचेते इमौ, पचते पचेते पचन्ते, पचेते इति द्विवचनं ए, पचेते इमौ न यान्तादेशः। अमी इति शब्दस्य विषये अहम् उक्तवान्। अमी इति ईकारस्य, अमी इत्यस्य ईकारस्य प्रगृह्यसंज्ञा अस्ति। तत्र अमी आश्रमाः, अहो अत्र भवान्, अहो इति शब्दः अस्ति। अहो शब्दस्य अपि एवं भवति, तत्र ओकारान्त, पूर्वम् उक्तवान् अहम्, ओकारान्त अव्ययम्, ओकारान्त अव्ययं भवति चेदपि एवं भवति इति प्रगृह्यसंज्ञा भवति। अहो अत्र भवान्, आश्चर्येण वदति, कमपि कुत्रापि दृष्टवान्, यदा वस्तुतः भवतः गृहपार्श्वे श्वः अहं भवामि, तर्हि भवन्तः अपि एवं पृच्छेयुः, अहो अत्र भवान् कथम् इति आश्चर्यम्। अहो इति आश्चर्य एक्स्क्लमेटरी, आश्चर्यसूचक तत्र अव्ययमस्ति। अहो अत्र भवान्, न अत्र पूर्वरूपं भवति, अत्र पूर्वरूपसन्धि न भवति। आ एवं नु मन्यसे इति पश्यतु, आ इति अत्र अव्ययम्, आ इति अव्ययम्, आङ् नास्ति, आ इति अव्ययं प्रगृह्यसंज्ञा, आ एवं नु मन्यसे, आ एवं नु मन्यसे इति अस्ति। इति अहं निमिषत्रयम् अधिकं स्वीकृतवान्, तदेतदर्थं स्वीकृतवान्, अद्य एतत् समापयामि इति मम विचारः आसीत्। इति अत्र स्वरसन्धयः इति विषयः समाप्तः। अस्तु, धन्यवादः। मङ्गलश्लोकं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।